अभिवादे अहमस्मि लता। अत्र भवतां स्वागतम् एतस्मिन् डीडी न्यूज़ वार्ता प्रसारणे। अथ प्रमुखाः वार्ताः। पश्चिमबंगालराज्ये द्वितीयचरणाय निर्वाचनप्रचारः चरमस्तरे। प्रधानमन्त्री नरेन्द्र मोदी अद्य दमदम जादवपुरयोः सम्बोधयेत् विजयसङ्कल्पसभाम्। अन्यानि दलानि अपि प्रचारे सन्ति सर्वशक्त्या तत्र रतानि। वाशिंगटन डीसी इत्यत्र न्यू इंडिया कॉन्फ्रेंस अर्थात् नवभारतसम्मेलनस्य आयोजनम्। अधिवैश्विकमञ्चं भारतस्य वर्धमानभूमिकामाश्रित्य भवेत् मन्थनम्। भारत-संयुक्तराज्य अमेरिकादेशयोः सम्बन्धान् दृढीकरणाय प्रबलतया प्रतिपादनम्। बिहार विधानसभायाः एकदिवसीयं विशेषसत्रमद्य। मुख्यमंत्री सम्राट चौधरी सदने प्रस्तुयात् विश्वासप्रस्तावम्। संयुक्तराज्यामेरिकादेशस्य राष्ट्रपतेः डोनाल्ड ट्रम्प इत्येतस्य समुद्घोषणा। इस्राएल लेबनान इत्येताभ्यां त्रिसप्ताहावधये पुनः वर्धितः युद्धविरामः। संयुक्तराज्य अमेरिकादेशेन प्रख्यापितः लेबनान इत्येतस्मै हिजबुल्लाह इत्यतः सुरक्षाविश्वासः। खेलवार्तायां काहिरा नगरे ISSF इत्येतस्य कनिष्ठवर्गीय लक्ष्यवेध विश्वचषक प्रतियोगितायां भारतस्य भद्रतरं प्रदर्शनम्। प्राचीवंशिकाभ्यां जितं स्वर्णपदकं नारेन प्रणवः अर्जयत् कांस्यपदकम्। पदकतालिकायां भारतं शीर्षस्तरे। साम्प्रतं वार्ताः विस्तरेण। पश्चिमबंगालराज्ये द्वितीयचरणाय निर्वाचनप्रचारः चरमस्तरे अस्ति। प्रधानमन्त्री नरेन्द्र मोदी दमदम जादवपुरयोः विजयसङ्कल्पसभाम् अद्य सम्बोधयेत्। अनेन सहैव अमितशाहः अपि हिंगलगंज उत्तरपाड़ा इत्यनयोः स्थानयोः जनसभाद्वयं सम्बोधयेत्। अथ सायंकाले जगतदल विधानसभायाम् एकं च मार्गीय प्रदर्शनं कुर्यात्। तत्रैव प्रधानमन्त्री नरेन्द्र मोदी पश्चिमबंगालस्य मथुरापुरे विजयसङ्कल्पसभां गतदिने समबोधयेत्। प्रधानमन्त्री कथितवान् यत् पश्चिमबंगाले परिवर्तनस्य झञ्झावातः प्रचलति। असौ उक्तवान् यत् राज्यस्य निर्मम प्रशासनम् उत्खातुम् अयम् एव समुचितः समयः अस्ति। प्रथमचरणस्यापि महतः मतदानस्य उल्लेखं कुर्वन् प्रधानमन्त्री मोदी उक्तवान् यत् राज्ये मतदानस्य मानकाः ध्वस्ताः भवन्ति। प्रधानमन्त्री विश्वासम् अभिव्यक्तवान् यत् एतेषु निर्वाचनेषु टीएमसी दलस्य भयं पराजयेत्। भाजपा दल विश्वासः च जयेत्। तेन उक्तं यत् बंगालस्य नारीशक्तिः परिवर्तनस्य नेतृत्वं करोति। तत्र प्रधानमन्त्रिणा बंगालराज्यस्य ममता प्रशासनं व्यङ्ग्यवचोभिः आलोचितम्। अथ केन्द्रप्रशासनस्य जनकल्याणयोजना अपि चर्चिता। मे मासिकस्य चतुर्थदिनाङ्कस्य मतगणनाम् उल्लिखन् प्रधानमन्त्री एतत् टीएमसी दलस्य अन्तिमतिथित्वेन उक्तवान्। तेन उक्तं यत् बंगालतः तृणमूलदलस्य विदा नियता अस्ति। राशन लेना हो तो भी कटमनी देनी पड़ती है। यहां तक कि खेत में किसान मेहनत करता है, पसीना बहाता है, लेकिन मथुरापुर मंडी में टीएमसी का सिंडिकेट बैठा है, वहां उसको कटमनी देनी पड़ती है। भाइयों बहनों, 15 साल के इस सिंडिकेट सिस्टम की एक्सपायरी डेट आ गई है। वो एक्सपायरी डेट आप लिख करके रखिए, वो तारीख है 4 मई। मैं टीएमसी के गुंडों से भी कहना चाहता हूं, 4 मई ये टीएमसी के सिंडिकेट और महाजंगल राज की एक्सपायरी डेट है।
अतः प्राक् प्रधानमन्त्री पश्चिमबङ्गालराज्ये विधानसभायाः द्वितीयचरणात्मकं निर्वाचनम् उद्दिश्य नादिया-जनपदस्य कृष्णानगरे अपि जनसभां सम्बोधितवान्। तेन निर्वाचनप्रक्रियाविषये उक्तं यत् राज्ये एतद्वारं निर्वाचने हिंसा प्रायः अल्पतरा अस्ति। 50 वर्षाणाम् इतिहासे एतत् प्रथमवारम् अस्ति। अतः जनाः भयमुक्ताः भूत्वा मतदाने प्रतिभागितां कुर्वन्ति। पंद्रह साल बाद ये साफ दिख रहा है, बंगाल के किसान खेत से लेकर मंडी तक हर भय से मुक्ति के लिए वोट दे रहे हैं। यानी बंगाल में हर क्षेत्र, हर वर्ग अब बीजेपी के भरोसे को एक मौका देना चाहता है। हर कोई कह रहा है भय आउट, भय भय भय। प्रधानमन्त्री नरेन्द्र मोदी पश्चिमबङ्गालस्य बेलूरुमठम् अपि गतदिने एव गतवान्। यद् रामकृष्ण मिशन रामकृष्णमठ इत्यनयोः वैश्विकः मुख्यालयः अस्ति। हावड़ानगरे हुगली नदी तटस्थितस्य अस्य मठस्य स्थापनां 97-तमाब्दे स्वामी विवेकानन्दः कृतवान्। एतत् आध्यात्मिकतायै भव्यवास्तुकलायै विश्वप्रसिद्धमस्ति। तत्र बेलूरुमठं प्राप्य प्रधानमन्त्री मोदी स्वामी रामकृष्ण परमहंसवर्यायै स्वामी विवेकानन्दवर्याय च श्रद्धासुमनांसि अर्पितवान्। एतस्मिन् अवसरे असौ तत्र धर्मगुरून् अपि अमिलत्। मुख्य निर्वाचनायुक्तः ज्ञानेशकुमारः उक्तवान् यत् पश्चिमबङ्गाल विधानसभा निर्वाचनस्य प्रथमे चरणे स्वतन्त्रतायाः पश्चात् सर्वाधिकतमं मतदानप्रतिशतम् अस्ति। प्रथमचरणस्य निर्वाचने पश्चिमबङ्गालस्य 16 जनपदानां 52,100 आसनेभ्यः सुदृढसुरक्षाव्यवस्थायां मतदानम् आरब्धम्। येषु आसनेषु 67,100 महिलाः समेत्य 78,1400 प्रत्याशिनः निर्वाचनरणे सन्ति। तावद् राज्ये द्वितीयचरणस्य निर्वाचने 42,100 आसनेषु एप्रिल् मासस्य 29 दिनाङ्के मतदानं नियतमस्ति। अथ मतगणना मे मासिके 4 दिनाङ्के नियता अस्ति। तत्रैव तमिलनाडु विधानसभा निर्वाचने अपि मतदानस्य मानकाः ध्वस्ताः। निर्वाचनायोगस्य अनुसारं गुरुवासरे राज्ये 85% अधिकं मतदानम् अभवत्। एतद्धि अधुना यावत् स्वतन्त्रतायाः पश्चात् अधिकतमम् अस्ति। 5.5 कोटितोप्यधिकैः मतदातृभिः 34,200 आसनेषु प्रत्याशिनां नियतिः नियतीकृता। अपरत्र पश्चिमबङ्गाल विधानसभा निर्वाचनस्य द्वितीयचरणाय समाचर्यमाणे निर्वाचनप्रचाराभियाने सकलानि अपि दलानि प्रचारं कुर्वन्ति। एतस्मिन् क्रमे भाजपादलस्य वरिष्ठः नेता केन्द्रीय गृहमन्त्री च अमितशाहः गतदिने हुगली क्षेत्रस्य बालागढ़स्थले जनसभां सम्बोधितवान्। सत्तारूढं प्रशासनम् आक्षिपन् अमितशाहः श्यामाप्रसाद मुखर्जी वर्यं स्मरन् कथितवान् यत् राज्ये भाजपा इत्येतस्य दलस्य प्रशासनं विजयिष्यते चेत् श्यामाप्रसाद मुखर्जी वर्यस्य एकं भव्यं स्मारकं तत्र स्थापयिष्यते। प्रधानमन्त्रिणः नरेन्द्रमोदिनः नेतृत्वे भारतस्य परिवर्तमानपरिदृश्यस्य वैश्विकभूमिकायाः हिन्द प्रशान्त क्षेत्रे शक्तिसन्तुलनस्य अथ भारत संयुक्तराज्य अमेरिका देशयोः सम्बन्धान् च दृढीकरणस्य उद्देश्येन हडसन इति संस्थाने वाशिंग्टन डीसी इत्यत्र न्यू इंडिया कॉन्फ्रेंस अर्थात् नवभारत सम्मेलनस्य आयोजनं विहितम्। सम्मेलने अधिवैश्विकमञ्चं भारतस्य वर्धमानभूमिकामाश्रित्य मन्थनम् अभवत्। एतस्मिन् सम्मेलने राष्ट्रिय स्वयंसेवक संघस्य सरकार्यवाहः दत्तात्रेय होसबाले इत्यसौ उक्तवान् यत् यदि संयुक्तराज्य अमेरिका देशः अपि भारतेन सह रणनीतिक संविभागिताम् इच्छति
तर्हि भद्रतरसम्बन्धानाम् आवश्यकता अस्ति, यद्धि पारस्परिकविश्वाससमानावसरत्वेन एव सम्भवति। एतस्मिन् सम्मेलने भारत-संयुक्तराज्य अमेरिकादेशयोः सम्बन्धान् दृढीकरणाय प्रबलतया प्रतिपादनम् अभवत्। बिहार विधानसभायाः एकदिवसीयं विशेषसत्रम् अद्य प्रातः 11 वादने आहूतमस्ति। तत्र हि मुख्यमन्त्री सम्राट चौधरी सदने विश्वासप्रस्तावं प्रस्तुतं कुर्यात्। उत्तरप्रदेश प्रशासनेन एप्रिल मासस्य 30 दिनाङ्के विधानसभामण्डलस्य विशेषसत्रं समाहूतं स्यात्। एतत् सम्बद्धा घोषणा अपि प्रशासनेन पूर्वं विहिता अस्ति। विशेषसत्रमेतत् महिलारक्षणसम्बद्धं स्यात्, यत्र एकदिनात्मके सत्रे चर्चया सह प्रस्तावः पारितः स्यात् इति अनुमीयते। एतस्मिन् सत्रे विपक्षिदलानां व्यवहारविषये अपि निन्दाप्रस्तावः प्रस्तोतुं शक्यते। विपक्षिदलैः तावत् महिलारक्षणविधेयकम् आलक्ष्य विरोधः प्रकटितः आसीत्, यस्य अनन्तरं योगी प्रशासनेन पदक्षेपः एषः समाचर्यमाणः अस्ति। विदेशमन्त्री डॉक्टर एस जयशंकरः नवदिल्ल्यां ब्रिटेन देशस्य राष्ट्रिय सुरक्षा परामर्शकं जोनाथन पॉवेल इत्यमुम् अमिलत्। विदेशमन्त्री डॉक्टर एस जयशंकरः स्वकीये सामाजिके सञ्चारपटले एक्स इत्यत्र स्थापयन् सूचितवान् यत् अस्माकं चर्चा क्षेत्रीय वैश्विक सुरक्षा प्रकरणैः सह भारतं ब्रिटेन इत्येतं च अन्तरा वर्धमाने पारस्परिके सहयोगे केन्द्रिता आसीत्। भारतोज्बेकिस्तान देशयोः मध्ये ऐषमः डस्लिक् इत्याख्यः संयुक्तसैन्याभ्यासः प्रवर्तमानः अस्ति। उज्बेकिस्तान देशस्य नमङ्गन क्षेत्रे एप्रिल मासस्य 12 दिनाङ्कतः आरब्धः सैन्याभ्यासः एषः परश्वः यावत् अनुष्ठितः स्यात्। एतस्य अभ्यासस्य उद्देश्यं देशद्वयगतसैन्यशक्तिकौशलप्रवर्धनम् अस्ति। संयुक्तराज्य अमेरिका देशस्य राष्ट्रपतिना डोनाल्ड ट्रम्प इत्यनेन इस्राएल लेबनान इत्यनयोः संघर्षम् आलक्ष्य समुद्घोषणा कृता। ट्रुथ इति सामाजिके सञ्चारपटले तेन इस्राएल लेबनान इत्येताभ्यां 3 सप्ताहावधये पुनः वर्धितः युद्धविरामः इति सूचितम्। संयुक्तराज्य अमेरिका देशेन प्रख्यापितः लेबनान इत्येतस्मै हिजबुल्ला इत्येतः सुरक्षाविश्वासः अभिव्यक्तः। बद्रीनाथ धाम्नः द्वाराणि गतदिने प्रातःकाले श्रद्धालूनां दर्शनार्थम् उद्घटितं गतानि। मन्त्रोच्चारपुरस्सरं विधिविधानेन मन्दिरस्य द्वाराणाम् उद्घाटनसमये उत्तराखण्डस्य मुख्यमन्त्री पुष्कर सिंह धामी इत्येषः अपि उपस्थितः आसीत्। तावत् पवित्रे एतस्मिन् अवसरे सहस्रशः भक्ताः भगवतः बद्रीनाथस्य दर्शनार्थं तत्र प्राप्तवन्तः। प्रतिवर्षानुगुणम् ऐषमः अपि वर्षे मन्दिरपरिसरं निकषा स्थितानि प्राचीनमठमन्दिराणि पुष्पैः सज्जितानि आसन्। अत्रान्तरे श्रद्धालूनां सुरक्षां ध्यात्वा सुरक्षायाः अपि तत्र सुदृढाः प्रबन्धाः उपकल्पिताः आसन्। क्रीडावार्तायां काहिरानगरे ISSF इत्येतस्य कनिष्ठवर्गीय लक्ष्यवेध विश्वचषकप्रतियोगितायां भारतस्य भद्रतरं प्रदर्शनं स्थितम्। तत्र प्राची गायकवाड वंशिकाभ्यां स्वर्णपदकं जितम्, अथ नारेन प्रणवः अपि कांस्यपदकम् अर्जयत्। भारतीय क्रीडकानां प्रदर्शनेन भारतम् एतस्यां पदकतालिकायां शीर्षस्तरे अस्ति। एतेन सहैव एतद्वार्ता संस्करणम् अधुना सम्पद्यते। अभिनववार्ताभिः सह पुनः उपस्थास्यामः। तावत् शुभं भूयात्।